भगवद्गीते अष्टादशोऽध्यायः 51 श्लोकम्। बुद्ध्या विशुद्धया युक्तो धृत्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषो युधस्य च विविक्तसेवी लक्वाशी यदवागाय मानसक ध्यानयोगपरो नित्यं वैराग्यं सबभाषितक अहङ्कारं बलं दर्भं कामक्रोधं परिग्रहं विमुच्य निर्मम शान्तो ब्रह्मभूयाय कल्पते। ब्रह्मभूत प्रसन्नात्मा न शोचति न काङ्क्षति समसर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या मामभिजानाति यावान् यच्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विचते तदनन्तरं सर्वकर्माण्यभीशता कुर्वाणो मध्यभाषयः मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययं चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगम् उपाश्रित्य मच्चित्त सततं भव मच्चित्त सर्वदुर्गाणि मत्प्रसादादरिष्यसि अथ चेद्वमहङ्कारा न श्रोष्यसि विनङ्क्षसि यदहङ्कारमाश्रित्य न योत्यस्य मदि इति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस् अवचोऽपि तत् ईश्वर सर्वभूतानां कृत्ये चेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया त्वमेव चरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं कृत्याकृत्यधरं मया विमृशैत तशेषेण यदेच्छसि तथा कुरु सर्वकुख्यतमं भूय शृणु मे परमं वचः इष्टोषि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि सत्यं ते प्रतिजाने प्रियोषि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वभावेभ्यो मोक्षयिष्यामि मा शुचः इदं ते नादभस्काय न भक्ताय कदाचन न च शुश्रूषवे वाच्यं न च मां योऽप्यशूयते य इमं परमं गुह्यं मद्भक्तेषु अभिदास्यते भक्तिं मयि परां कृत्वा मामे वैशत्य संशयः न च तस्मान् मनुष्येषु कच्चिन्मे प्रियकृत्तमः भविता न च मे तस्यादन्य प्रियतरो भुवि अद्येष ते च यमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाह मिष्टशामिति मे मतिः श्रद्धावान् अनसूयच्च शृणुयादपि यो नरः शोविमुक्त शुभालोकान् प्राप्नुयात् पुण्यकर्मणां कच्चिदेतच्छ्रुतं पार्थ द्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः पृष्टं स्नते धनञ्जय अर्जुन उवाच नष्टो मोहः स्मृतिर्लब्ध्वा तत्प्रसादान् मयाच्युत स्थितोऽस्मि कथसन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्यकं वासुदेवस्य पार्थस्य च महात्मनः संवादमिममश्रौष अद्भुतं रोमकर्षणं व्यासप्रसादात् श्रुत्वा नेतत्कुह्यमहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथय स्वयं राजन् संस्मृत्य संवादमिमम् अद्भुतं केशवार्जुनयो पुण्यं पश्यामि स मुहुर्मुहुः तच्च संसृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजन् पश्यामि च पुनः यत्र योगेश्वरो कृष्णो यत्र पार्थो धनुर्धरः तत्र शीर्विजयो भूति ध्रुवानीतिर्मतिर्ममः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा सद्गुरुनाथ महाराज की